संस्कृत ईपीजी पाठशालायां भवतां सर्वेषां स्वागतम् अस्ति। अहम् अस्मि डॉक्टर सुमन कुमार झा। अहम् श्री लाल बहादुर शास्त्री राष्ट्रीय संस्कृत विद्यापीठस्य मानित विश्वविद्यालयस्य साहित्य विभागे सहायकाचार्य पदे कार्यरतो अस्मि। अद्य संस्कृत ईपीजी पाठशालायां नाट्यशास्त्रस्य सप्तमाध्यायम् अधिकृत्य व्याख्यानं करोमि। तत्रापि व्याख्यानेस्मिन् विशेषरूपेण व्यभिचारीभावस्य स्वरूपं, व्यभिचारीभावानां संख्या अथ च तेषां व्यभिचारीभावानां लक्षणम्, उदाहरणम्, अभिनयः, प्रयोगश्चेति विषयाः पाठेस्मिन् सम्मिलिताः सन्ति। तेषां सर्वेषां विषयानां निरूपणं पाठेस्मिन् भविष्यति इति। संस्कृत साहित्य शास्त्रस्य प्रारंभः वैदिक कालादेव प्राप्यते। वेदेषु संस्कृत काव्य शास्त्रस्य, नाट्य शास्त्रस्य च बीजानि समुपलभ्यन्ते। यथा च उक्तं भरत मुनिना, जग्रह पाठ्यम ऋग्वेदात् सामभ्यो गीतमेव च, यजुर्वेदाद् अभिनयान् रसानाथर्वनादपि इति। यद्यपि वेदेषु काव्यशास्त्रस्य, नाट्यशास्त्रस्य च बीजानि प्राप्यन्ते, तथापि साहित्यशास्त्रस्य प्रप्रथमः समुपलभ्यमानः प्रामाणिकश्च ग्रन्थः नाट्यशास्त्रमेव। यद्यपि ग्रन्थस्यास्य प्रधानं लक्ष्यं नाट्यसंरचना, नाट्याभिनयः, प्रेक्षागृहनिर्मितिः, रंगमञ्चनिर्माणम् इत्यादयः नानाविषयाः सन्ति, तथापि नाट्यशास्त्रस्य प्रधानं विषयं तु रसभावयोः निरूपणम् एव दृश्यते। यतः रसः एव नाट्यस्य सर्वप्रमुखं तत्त्वं। यथा च उक्तं भरतमुनिना, नहि रसादृते कश्चित् अर्थः प्रवर्तते। अत एव नाट्यशास्त्रस्य षष्ठाध्यायः रसाध्यायः कथ्यते, यस्मिन् षष्ठे अध्याये रसस्वरूपं, कथं रसः आस्वाद्यते, रसनिष्पत्तेः का प्रक्रिया विद्यते, के के रसाः सन्ति, तेषां रसानां कथं प्रयोगः कर्तव्यः, तत्र रससूत्रं किमस्ति, यथा च उक्तं मुनिना विभावानुभवव्यभिचारिसंयोगात् रसनिष्पत्तिः इति। रससूत्रमपि षष्ठेऽध्याये तेन निरूपितम्। अथ च रसेषु कः रसः प्रधानः, कः च गौणः इत्यपि विषयः तत्र प्रतिपादितम्। कस्मात् रसात् कः अन्यः रसः आविर्भूतः, तदपि भरतमुनिना तत्र षष्ठेऽध्याये प्रतिपादितम्। तत्रैव यत् रससूत्रं, यत् रसानुभूतिप्रक्रिया भरतमुनिना निरूपिता अस्ति षष्ठेऽध्याये, तत्र अभिनवगुप्तपादाचार्येण नाट्यशास्त्रस्य अभिनवभारतीटीकायां तत्र रससूत्रस्य चतुर्विधं यत् प्रसिद्धं व्याख्यानं विद्यते, तत्र तेषां सर्वेषां व्याख्यानानां यथा भट्टलोलटस्य व्याख्यानं, भट्टशङ्कुकस्य व्याख्यानं, भट्टनायकस्य व्याख्यानम्, अथ च अभिनवगुप्तपादाचार्यस्यापि यत् स्वव्याख्यानमस्ति, तत्सर्वं तत्र अभिनवभारतीटीकायां प्रतिपादितमस्ति। अत एव षष्ठाध्यायः रसाध्यायः, सप्तमाध्यायः च भावाध्यायः कथ्यते। यतः रसभावयोः सम्बन्धः नूनमेव महत्वपूर्णः अस्ति। तत्र मतं विद्यते, किं रसेभ्यो भावाः निष्पद्यन्ते, उत्वा भावेभ्यो रसाः निष्पद्यन्ते, उत्वा कश्चित् अन्यः पक्षः। एतेषां त्रयाणां पक्षाणां समाधानमपि तत्र मुनिना प्रतिपादितम्। अन्ते च निर्णीतं यत् भावेभ्यो रसाः अयमेव पक्षः समीचीनः पक्षः, सर्वैः आचार्यैः अयमेव पक्षः अङ्गीक्रियते। तत्र अभिनवगुप्तपादाचार्यस्य मतम् अपि प्रमाणं वर्तते। तत्र सप्तमे अध्याये पूर्वं तु भावस्य किं स्वरूपं भवति, भावस्य किं लक्षणं भवति, कथं भावानां निरूपणं जायते, अनन्तरं के के स्थायीभावाः सन्ति, तेषां सर्वेषां स्थायीभावानां किं स्वरूपं, किं लक्षणं, किं च उदाहरणं, कथं तेषां प्रयोगः जायते, तत् प्रतिपादितम्। अनन्तरं व्यभिचारीभावानां निरूपणं प्राप्यते। तत्र ये
त्रयस्त्रिंशत् व्यभिचारी भावाः सन्ति तेषां सर्वेषां व्यभिचारी भावानां सलक्षणं सोदाहरणं सप्रयोगः साधनयश्च निरूपणं तत्र प्राप्यते। तत्पश्चात् के सन्ति स्थायी भावाः, स्थायी भावस्य किं स्वरूपं, स्थायी भावानां किं लक्षणं, किं च उदाहरणं, कथं स्थायी भावस्याभिनयः प्रयोगश्च नाट्येषु काव्येषु जायते, तदपि मुनिना तत्र सप्तमे अध्याये प्रतिपादितम् अस्ति। अत्र पाठेऽस्मिन् विशेषरूपेण व्यभिचारीभावानां निरूपणं मया क्रियते। इदानीं रसभावयोः सम्बन्धः, नाट्यशास्त्रस्य षष्ठे अध्याये भरतमुनिना रसभावयोर्मध्ये कीदृशः सम्बन्धः अभिप्रेतः इत्यस्य विस्तरेण विचारः कृतः। तत्र सम्बन्धे अस्मिन् पक्षत्रयम् उपस्थापितं तेन, यथा किं रसेभ्यो भावानाम् अभिनिर्वृत्तिर्भवति इति प्रथमः पक्षः, उत आहो भावेभ्यो रसानामिति द्वितीयः पक्षः, केषाञ्चन मतं परस्पर सम्बन्धादि तेषाम् अभिनिर्वृत्तिर् इति तृतीयः पक्षः। अत्र च उच्यते मुनिना यत् भावेभ्यो रसानां निष्पत्तिः न तु रसेभ्यो भावानाम् अभिनिर्वृत्तिः, अथ च रसभावयोः परस्पर सम्बन्धेन रस निष्पत्तिर् इत्यपि पक्षः नोचितः, यथा च उक्तं तेन तन्न। कस्मात् निरसते हि भावेभ्यो रसानाम् अभिनिर्वृत्तिर् न तु रसेभ्यो भावानाम् अभिनिर्वृत्तिरिति भवन्ति चात्र श्लोकाः। नानाभिनय सम्बद्धान् भावयन्ति रसानिमान् यस्मात् तस्मादमी भावा विज्ञेया नाट्ययोक्तृभिः नाना द्रव्येर बहुविधैर व्यञ्जनं भाव्यते यथा एवं भावा भावयन्ति रसानभिनयैः सह न भावहीनोऽस्ति रसः न रसो न भावहीनोऽस्ति रसः न भावो रसवर्जितः परस्परकृता सिद्धिः तयोरभिनयै भवेत् व्यञ्जनौषधि संयोगो यथा अन्नं स्वादुतां नयेत् एवं भावारसाश्चैव भावयन्ति परस्परं यथा बीजाद् भवेद् वृक्षो वृक्षात् पुष्पं फलं यथा तथा मूलं रसा सर्वे तेभ्यो भावा व्यवस्थिताः। अभिनव गुप्त पादाचार्येन अपि अभिनव भारती टीकायां भावेभ्यो रस निष्पत्तिः इति अयमेव पक्षः सिद्धान्तरूपेण स्वीकृतः। भावारसान् भावयन्ति निष्पादयन्ति च रसापि भावान् भावयन्ति, भरतमुनेः कथनम् अस्ति यत् रसो भावहीनो न भवति न भावो रसहीनो भवति, भावारसान् भावयन्ति रसा भावेभ्यो भाव्यन्ते अतो भावाः कथ्यन्ते। इत्थं भरतानुसारेण भावेभ्यो रस निष्पत्तिरिति वस्तुतः भावः साधनं रसश्च साध्यः, भावेन विना रसानुभूतिरसम्भवा अकल्पनीया च। प्रायशः सर्वे आचार्याः भावेभ्यो रसानाम् अभिनिर्वृत्तिर् इति स्वीकुर्वन्ति। इदानीं भावस्वरूप विमर्शः, नाट्यशास्त्र सप्तमोऽध्यायः भावाध्याय नाम्ना ज्ञायते। अध्यायेऽस्मिन् सर्वप्रथमं भावस्वरूपं प्रतिपादितं भरतमुनिना, अनन्तरं विभावानुभाव विभावानुभाव सञ्चारी सात्विक स्थायी भावाः सलक्षणं सभेद प्रभेद सहिताः निरूपिताः तत्र, यथा च उच्यते किं खादिकैर्भावे तद्भाव भावनम्। अवलोकटीकायां धनिकेनापि उक्तं यत्तु रसान् भावयन् भावः इति कबेरन्तर्गतं भावं भावयन् भावः इति च, तदभिनयकाव्ययोः प्रवर्तमानस्य भावशब्दस्य प्रवृत्तिनिमित्तकथनम् इति। अर्थात् यो रसान् भावयन्ति उत वा कबेरन्तर्गतं भावं भावयति स भावः। काव्यनाट्ययोः प्रवृत्तस्य भावशब्दस्य द्विधा व्युत्पत्तिर्जायते, काव्ये प्रयुक्तस्य भावशब्दस्य व्युत्पत्तिर्भवति भावयतीति वा लोके यो भावशब्दः स तु भवतीति व्युत्पत्तया ज्ञायते। वस्तुतः नानाभिनयसम्बद्धान् रसान् भावयन्ति अथ च सामाजिकैः रसानुभूतिः क्रियते तस्माद्भावाः कथ्यन्ते। सन्दर्भेऽस्मिन् अभिनवगुप्तपादाचार्यस्य कथनं वर्तते, वयं तु ब्रूमः भावशब्देन तावत् चित्तवृत्तिविशेषाः एव विवक्षिताः इति। सत्यम् अपि भावाः चित्तवृत्तिरूपेण प्राणिमात्रेषु विद्यमानाः सन्ति, तत्र काश्चित्तवृत्तयः स्थायी भवन्ति काश्चिच्च अस्थायी चित्तवृत्तयः भवन्ति। स्थायी चित्तवृत्तयः सहृदय हृदये संस्काररूपे विद्यमानाः तिष्ठन्ति, ते एव स्थायी भावाः कथ्यन्ते। सर्वप्रथमं भावशब्दस्य व्युत्पत्तिः भरतमुनिना प्रस्तुता, यथा च भू इति करणे धातुः तथा च भावितं भासितं कृतम् इति अनर्थान्तरं, लोकेऽपि च प्रसिद्धम् अहो हि अनेन गन्धेन रसेन वा सर्वं मे भावितमिति
तच्च व्याप्त्यर्थम्। भाव शब्दः भूधातोः करणार्थे घञ प्रत्यये सति निर्मीयते, अतः भावो भासितं कृतम् इति समानार्थकाः सन्ति। लोके अपि प्रसिद्धिर्वर्तते यद् अहो अनेन गन्धेन रसेन वा सर्वं एव भावितं सुभासितं वा वर्तते। अत्र भावितम् इत्यस्यार्थो परिव्याप्तिरस्ति, अर्थात् भावशब्दो व्याप्त्यर्थं धारयति। अत्र च उच्यते अभिनवगुप्तपादाचार्येण कोह कबतेरवा कबनीयं काव्यं, तत्र च पदार्थवाक्यार्थो रसेषु एव पर्यवश्यते इति असाधारण्यात् प्राधान्याच्च काव्यस्यार्थाः रसाः। अर्थ्यन्ते प्राधान्येन इति अर्थाः, न तु अर्थशब्दो अभिधेयवाचि, स्वशब्दानभिधेयत्वं हि रसादीनां ध्वनिकारादिभिर्दर्शितम्। एवं काव्यार्थान् रसान् भावयन्ति इति भावाः। स्थायिव्यभिचारिकलापेनैव हि आस्वाद्यो अलौकिकार्थो निर्वर्तते, पूर्वं हि स्थायादिकम् अवगच्छन्ति ततः सर्वसाधारणतया आस्वादयन्ति। तेन पूर्वावगम गोचरीभूतः सन् उत्तरभूमिकाभागिनः आस्वादकस्य भावकः निष्पादकः इति। अत्र वागादयः शब्दाः तत् कर्मसु प्रयुक्ताः सन्ति, अर्थात् वाक्शब्दो वाण्यः कर्मणि, अङ्गशब्दो अङ्गस्य कर्मणि, सत्त्वशब्दश्च सत्त्वकर्मणि प्रयुक्ताः भवन्ति। अतो वर्णनात्मना वाचिकेन सन्निवेशबलनादिना अङ्गिकेन तथा आत्मनो अन्तर्भूत बाह्यगत सात्त्विकेनोपेतान काव्यार्थं भावयन्ति, तस्मात् ते भावाः कथ्यन्ते। अर्थात् सामाजिकजनम् अपि स्वचित्त व्यापण द्वारेण व्याप्नुवन्ति भावयन्ति च, सामाजिकात्मानम् इति भावः। सन्दर्भेऽस्मिन् नाट्यशास्त्रस्य सप्तमाध्याये श्लोकाः अपि प्राप्यन्ते, यथा विभावेनाहृतो यो अर्थो हि अनुभावैस्तु गम्यते, वागङ्गसत्त्वाभिनयैः स भाव इति सङ्गितः, वागङ्गमुखरागेण सत्त्वेनाभिनयेन च कबैरन्तर्गतं भावं भावयन् भाव उच्यते। भावात्मकाभिनयदृष्ट्या अत्र भावशब्दो वर्णितः। यो अर्थो विभावेन निष्पादितः अनुभावेन वाचिकाङ्गिकसात्विकाभिनयैश्च गम्यते अर्थात् प्रतीयते, स भावः कथ्यते। अपि च वाचिकाङ्गिकमुखरागसात्विकाभिनयैः कविहृदयगतं भावम् अभिभज्यमानेनापि भावः कथ्यते। इत्थं स्पष्टं यत् भावाः एकतः कविहृदये सन्निहितं भावं भावयन्ति, अपरतश्च सहृदयानां चेतः भावयन्ति इति वासितं कुर्वन्ति सुभासितं कुर्वन्ति। काव्ये वर्णिताः भावाः हृदयानां चेतांसि भावयन्ति सुभाषितं कुर्वन्ति, अनन्तरं च सामाजिकैः रसानुभूतिः क्रियते। सन्दर्भेऽस्मिन् सारदातनीयस्य विचारोऽपि श्लाघनीयः। तेनोक्तं भवप्रकाशनग्रन्थस्य प्रथमाधिकारे भावः स्यादभावनं भूतिरथ भावयतीति वा, अर्थात् अनुकार्यस्य रामादेः सुखदुःखादिभावैः सामाजिकहृदयस्थभावानां भावनम् एव भावः कथ्यते। पुनः भावस्य द्विधा व्युत्पत्तिः क्रियते, भूतिः भावयतीति वा, अर्थात् भवनम् इति भूतिः भावयतीति वा, तात्पर्यमस्ति यद्भवति तद्भावः अथवा यो भावयति स भावः। तत्र प्रथमे भूधातो आशयो भवति स्थितिः सत्ता, द्वितीये आशयो भवति व्यापनोति। तत्र शारदातनयेन विशिष्टार्थेन सह पञ्चधा भावभेदाः क्रियन्ते, यथा पदार्थो वा क्रिया सत्ता विकारो मानसो अथवा विभावश्चानुभावाश्च स्थायिनो व्यभिचारिणः सात्विकाश्चेति कथ्यन्ते भावभेदाश्च पञ्चधा। एतेषु पञ्चविधेषु भावेषु व्यभिचारिभावस्य निरूपणमपि महत्पूर्णमस्ति, अतः अत्र व्यभिचारिभावस्य निरूपणं क्रियते। इदानीं व्यभिचारिभावस्य स्वरूपनिरूपणम्। नाट्यशास्त्रस्य सप्तमे अध्याये स्थायिभावनिरूपणानन्तरं व्यभिचारिभावस्वरूपम् इत्थं निरूपयति भरतमुनिः। तदयथा अत्राह व्यभिचारिणः इति कस्मात् उच्यते, वि अभि इत्येतावुपसर्गो चर इति गत्यर्थो धातुः विविधम् आभिमुख्येन रसेषु चरन्ति इति व्यभिचारिणः, वाक् अङ्गसत्त्वोपेताः प्रयोगे रसान् नयन्ति इति व्यभिचारिणः। व्यभिचारिभावास्तु अस्थिरचित्तवृत्तयः, विभावानुभावापेक्षया हि एते विभिन्नरसानुकूलव्यवहारेण सञ्चरन्ति, अतः सञ्चारिणोऽपि कथ्यन्ते। एकस्मिन्नेव रसे अनेकेषां व्यभिचारिभावानाम् एकस्य च व्यभिचारिभावस्य अनेकेषु रसेषु व्यवस्थितिः दृश्यते। रसान् प्रति
विविधरूपेण सञ्चरित्वा ते वेते विकाराः व्यभिचारिभावाः सञ्चारिभावाः वा कथ्यन्ते। अस्थायिनीरित्यादौ अभिमुख्येन आभिमुख्येन इति अन्वयः आभिमुख्यश्च आस्वादविशेषव्यञ्जने सहायत्वमिति। वस्तुतः ये रसेषु नानारूपेण विचरन्ति परिपोषयन्ति च रसान्, येन रसाः आस्वाद्यन्ते ते व्यभिचारिणः सन्ति। एते स्थायिभावान् उपकृत्य झटित्येव गच्छन्ति। ये वाचिकाङ्गिक सात्विकाभिनयोपेताः प्रयोगे रसान् नयन्ति ते व्यभिचारिणः सन्ति। एते व्यभिचारिणः कथं रसान् प्रयोगे नयन्ति अत्र च उच्यते भरतमुनिना। अत्राः कथं नयन्ति इति उच्यते लोकसिद्धान्ते सह, यथा सूर्यः इदं दिनं नक्षत्रं वा नयति इति न च तेन बाहुभ्यां स्कन्धेन वा नयति, किन्तु लोकप्रसिद्धम् एतत्। यथा सूर्यो नक्षत्रं दिनं वा नयति इति एवमेव व्यभिचारिणः इति अन्वयः इति अवगन्तव्यः। व्यभिचारिभावम् इत्थम् लक्षयति दशरूपकारः यथा विशेषादाभिमुख्येन चरन्तु व्यभिचारिणः अस्थायुन्मग्निर्मग्नाः कल्लोला इव वारिधौ। यथा वारिधौ सत्येव कल्लोला उद भवन्ति विलीयन्ते च तद्वदेव रत्यादौ स्थायिनि सत्येवाविर्भाव तिरोभावाभ्याम् आभिमुख्येन चरन्तु वर्तमानानिर्वेदादयो व्यभिचारिणौ भावाः। अयमर्थः समुद्रस्थानीये स्थायिनी भावे ये कल्लोलस्थानीया निर्वेदादयः निमज्जनोन्मज्जन व्यतिकरेण रसात्मक परिणामं प्रति विशेषादानुकूल्येन चरन्ति ते व्यभिचारिणः कथ्यन्ते। विशेषणाभितो रत्यादीन स्थायिनः काये चारयन्ति सञ्चारयन्ति मुहुर्मुहुर् अभिव्यज्जयन्ति इति वा व्यभिचारिणः। यथा अर्णवे उन्मज्जन्तु निमज्जन्तु बुदबुदाः कल्लोलाः सागरस्य शोभाम् उत्कर्षं च वर्धयन्ति तद्रूपतां च यान्ति तद्वदेव व्यभिचारिणः स्वस्थायिनं पुष्णन्ति रसरूपतां च यान्ति। इत्थं रसानुभूतौ रसनिष्पत्तौ च व्यभिचारिभावस्य महती भूमिका परिलक्ष्यते। इदानीं व्यभिचारिभावभेदः भरतमुनिना त्रयस्त्रिंशत् व्यभिचारिभावाः प्रतिपादिताः नाट्यशास्त्रस्य सप्तमे अध्याये। यथा निर्वेदग्लानिशङ्काख्याः तथा सूयामदः श्रमः आलस्यं चैव दन्यं च चिन्ता मोह स्मृतिर्धृतिः व्रीडा च फलतः हर्षः आवेगो जडता तथा गर्भो विषादः उत्सुक्यं निद्रापसमार एव च सुप्तं विबोधो अमर्षश्चाप्य अभिहित्तं मथोग्रता मतिर्व्याधिः तथो नमादः तथा मरणं एव च त्रासश्चैव वितर्कश्च विज्ञेयाद्विचारिणः त्रयस्त्रिंशतमी भावाः समाख्यातास्तु नामतः। इत्थं निर्वेदादारभ्य वितर्कपर्यन्तं त्रयस्त्रिंशत् व्यभिचारी भावाः सन्ति। एतेषां त्रयस्त्रिंशत् व्यभिचारी भावानां निरूपणं नाट्यशास्त्रस्य सप्तमे अध्याये प्राप्यते। अत्र तेषु त्रयस्त्रिंशत् व्यभिचारी भावेषु श्रमः व्यभिचारी भावः। इदानीं श्रमो व्यभिचारी भावः भरतमुनिः श्रम व्यभिचारी भावम् इत्थं निरूपयति। श्रमो नामको व्यभिचारी भावो अध्व व्यायाम सेवनादिभिर्विभावैः समुत्पद्यते। श्रमस्याभिनयो गात्र परिमर्दनेन गात्र संवाहनेन दीर्घश्वासेन विजृम्भितेन मन्दपदोत् प्रेक्षणेन नयन मुख विकूणनेन स्थितकारेण चानुभावैः प्रयुक्तव्यः करणीयः वा। यथा चोचते भरतमुनिना निरित्ताध्यव्यायामान्तरस्य सञ्जायते श्रमो नाम निःश्वासखेदगमनैः तस्याभिनयः प्रयोक्तव्यः। अर्थात् निरित्तात् दीर्घयात्रातः व्यायामाच्च शरीरे श्रमः उत्पद्यते। दीर्घनिःश्वासेन शिथिलगत्या च तस्याभिनयो भवेदिति। शृणाति हन्ति यो अङ्गानि स श्रमः परिकीर्तितः। श्रमो नाम खेदः दशरूपकारेण तु श्रमः खेदो अद्वरत्यादेः स्वेदो अस्मिन् मर्दनादयः। अर्थात् मार्गे गमनकारणात् सुरताच्च जनितो खेदः श्रमः कथ्यते। अत्र स्वेदमर्दनादयो अनुभावाः भवन्ति। पण्डितराजगन्नाथः श्रम व्यभिचारिभावम् इत्थं निरूपयति। बहुतर शारीरव्यापारजन्मा निःश्वासाङ्गसंवर्धनिद्रादिकारणीभूतः खेदविशेषः श्रमः। अत्र शरीरव्यापारो दूरगमन बहुभारवाहनादि
ಸ್ವಾದಿ ಶ್ರಮಶ್ಚ ಕಾರಣತೆಯ ವಿಭಾವ ನಿಶ್ವಾಸಾದಯಶ್ಚ ಕಾರ್ಯತೆಯ ಅನುಭಾವ ಖೇದೋ ದುಃಖಾಭಿನ್ನ ಚಿತ್ತವೃತ್ತಿ ವಿಶೇಷೇವ ಗಾತ್ರ ಸಂವಾಹನಾದಿರನುಭಾವೈಶ್ಚ ಶ್ರಮೋ ಜ್ಞೇಯ. ಉದಾಹರಣಂ ಯಥಾ ಉತ್ತರ ರಾಮಚರಿತೆ ಅಲಸಲುಲಿತ ಮುಗ್ಧಾನ್ಯಧ ಸಂಜಾತೆ ಖೇದಾದ ಶಿಥಿಲ ಪರಿರಂಭೈರ ದತ್ತ ಸಂವಾಹನಾನಿ ಪರಿಮೃದಿತ ಮೃಣಾಲಿ ದುರ್ಬಲಾನ್ಯಂಗಕಾನಿ ತ್ವಮುರಸಿ ಮಮ ಕೃತ್ವಾ ಯತ್ರ ನಿದ್ರಾಮವಾಪ್ತ. ಅತ್ರ ಮಾರ್ಗಗಮನ ಜನಿತಶ್ರಮೋ ವಿದ್ಯತೆ ತತ್ರ ಗಲಾನೀಸನ ಶ್ರಮಯೋಹ ಮಧ್ಯೆ ಕಿಂ ಪಾರ್ಥಕ್ಯಂ ಇತ್ಯಪಿ ಪ್ರದರ್ಶತಿ. ಯಥಾ ಗ್ಲಾನೇಹ ಆದಿ ವ್ಯಾಧಿಜನ್ಯ ಬಲಹಾನಿಜನ್ಯತ್ವಾತ್ ಶ್ರಮಸ್ಯ ಚ ಬಲ ಸದಭಾವೇ ಅಪಿ ಶಾರೀರ ವಿಪುಲ ವ್ಯಾಪಾರಜನ್ಯತ್ವಾನ್ ಮಿಥೋ ವೈಲಕ್ಷಣ್ಯಮಿತಿ ಸಾರಂ. ಸುರತಾತ ಉತ್ಪನ್ನಸ್ಯ ಶ್ರಮಸ್ಯಾಪಿ ಉದಾಹರಣಂ ದಶರೂಪಕ ದಶಗಂಗಾಧರಾದೀಷು ಗ್ರಂಥೇಷು ಪ್ರದರ್ಶಿತಂ ಅಸ್ತಿ. ಇದಾನೀಂ ಆಲಸ್ಯಂ ಆಲಸ್ಯಂ ನಾಮಕಂ ಸಪ್ತಮಂ ವ್ಯಭಿಚಾರಿ ಭಾವಂ ಇತ್ಥಂ ನಿರೂಪಯತಿ ಭರತಮುನಿಃ ನಾಟ್ಯಶಾಸ್ತ್ರಸ್ಯ ಸಪ್ತಮೇ ಅಧ್ಯಾಯೇ. ಆಲಸ್ಯಂ ನಾಮಕೋ ವ್ಯಭಿಚಾರಿ ಭಾವಃ ಖೇದ ವ್ಯಾಧಿ ಗರ್ಭ ಸ್ವಭಾವ ಶ್ರಮಾತಿ ತೃಪ್ತ್ಯಾದಿಭಿರ್ ವಿಭಾವೈಃ ಸ್ತ್ರೀ ನೀಚ ಪ್ರಕೃತಿ ಜನೇಷು ಚ ಸಮುತ್ಪದ್ಯತೆ. ಅಸ್ಯಾಭಿನಯಃ ಸರ್ವವಿಧ ಕಾರ್ಯೇಷು ಅರುಚಿ ಪ್ರದರ್ಶನೇನ ಶಯನೇನ ಆಸನೇನ ನಿದ್ರಯಾ ತಂದ್ರಯಾದಿಭಿರನುಭಾವೈಃ ಪ್ರಯುಕ್ತವ್ಯಃ. ಯಥಾ ತದ್ ಅಭಿನಯೇತ ಸರ್ವಕರ್ಮಾನ ಅಭಿಲಾಪ ಶಯನಾಸನ ನಿದ್ರಾ ತಂದ್ರಾ ಸೇವನಾದಿಭಿರನುಭಾವೈಃ. ಶ್ಲೋಕಶ್ಚಾಪಿ ವರ್ತತೆ ನಾಟ್ಯಶಾಸ್ತ್ರಸ್ಯ ಸಪ್ತಮೇ ಅಧ್ಯಾಯೇ. ಆಲಸ್ಯಂ ತು ಅಭಿನೇಯಂ ಖೇದೋಪಗತಂ ಸ್ವಭಾವಜಂ ಚಾಪಿ ಆಹಾರವರಜಿತಾನಾಮ ಆರಂಭಾನಾಮನಾರಂಭಾತ್. ಅರ್ಥಾತ್ ಖೇದ ಸ್ವಭಾವೋತ್ಪನ್ನಸ್ಯ ಆಲಸ್ಯಾಭಿನಯಃ ಭೋಜನಂ ವಿಹಾಯ ಅನ್ಯೇಷಾಂ ಸರ್ವೇಷಾಂ ಕರ್ಮಣಾಂ ಅನಾರಂಭಾತ್ ಭವೇತ್. ಅಂಗಾನಾಂ ಯದ್ ಅನುಲ್ಲಾಸಃ ತದ್ ಆಲಸ್ಯಂ ಉದಾಹೃತಂ. ದಶರೂಪಕಾರಃ ಆಲಸ್ಯಂ ಇತ್ಥಂ ನಿರೂಪಯತಿ. ಆಲಸ್ಯಂ ಶ್ರಮ ಶ್ರಮಗರ್ಭಾದೈರ ಜಾಡ್ಯಂ ಜೃಂಭಾಸಿತಾದಿಮತ್. ಅರ್ಥಾತ್ ಪರಿಶ್ರಮ ಗರ್ಭಾದಿಜನಿತಂ ಜಾಡ್ಯಂ ಆಲಸ್ಯಂ ಕಥ್ಯತೆ. ವಸ್ತುತಃ ಕಾರ್ಯೇಷು ಅನಾದರಃ ಆಲಸ್ಯಂ. ಪಂಡಿತರಾಜ ಜಗನ್ನಾಥಸ್ತು ಆಲಸ್ಯಂ ಇತ್ಥಂ ನಿರೂಪಯತಿ. ಅತಿತೃಪ್ತಿ ಗರ್ಭವ್ಯಾಧಿ ಶ್ರಮಾದಿಜನ್ಯಾಚಿತ ಸಹ ಕ್ರಿಯಾನುನಮುಖತ ಆಲಸ್ಯಂ. ಉದಾಹರಣಂ ಯಥಾ ನಿಖಿಲಾಂ ರಜನೀಂ ಪ್ರಿಯೇಣ ದೂರಾದುಪಯಾತೇನ ವಿಬೋಧಿತಾ ಕಥಾಭಿಃ ಅಧಿಕಂ ನಹಿ ಪಾರಯಾಮಿ ವಕ್ತುಂ ಸಖೀಮಾ ಜಲ್ಪತವಾಯಸೀರಸಜ್ಞಾ. ಅತ್ರ ಹಿ ಪ್ರಿಯಾಗಮನ ದ್ವಿತೀಯ ದಿವಸೇ ಮುಹುರ್ನಿಶಾವೃತಾಂತಂ ಪೃಚ್ಛತಿಂ ಸಖಿಂ ಪ್ರತಿ ರಜನೀಜಾಗರಣ ಜನಿತಾಲಸ್ಯಾಯಾಃ ಕಶ್ಚಾಶ್ಚಿದ್ ಉಕ್ತಿ. ಅತ್ರ ರಜನೀಜಾಗರಣಂ ವಿಭಾವಃ ಅಧಿಕ ಸಂಭಾಷಣಾಭಾವೋ ಅನುಭಾವಃ. ಪಂಡಿತರಾಜೇನ ಜಡತಾ ಗ್ಲಾನಿಭ್ಯಾಂ ಆಲಸ್ಯಸ್ಯ ಪಾರ್ಥಕ್ಯಮಪಿ ಪ್ರತಿಪಾದಿತಂ. ಯಥಾ ಗ್ಲಾನೌ ಜಡತಾಯಾಂ ಆಲಸ್ಯೇ ಚ ಕಾರ್ಯಾಕರಣರೂಪೋ ಅನುಭಾವಃ ಏಕ ಏವಿತಿ ತೇಷಾಂ ಅಭೇದೋ ನ ಶಂಕನೀಯಃ. ಗ್ಲಾನಾವಸಾಮರ್ಥ್ಯಂ ನ ಆಲಸ್ಯಮಿತಿ ಗ್ಲಾನಿತೋ ಭೇದಸ್ಯ. ಜಡತಾಯಾಮ ಕಾರ್ಯಾಕಾರ್ಯ ವಿವೇಕ ಶೂನ್ಯತ್ವಂ ನ ಆಲಸ್ಯಮಿತಿ ಜಡತಾಯಾಶ್ಚ ಭೇದಸ್ಯ ಸ್ಫುಟತ್ವಾದಿತಿ ತಾತ್ಪರ್ಯಂ. ಆಲಸ್ಯ ವಿಚಾರಿ ಭಾವಸ್ಯ ನಿರೂಪಣೆ ವಿಶ್ವನಾಥ ಶಾರದಾತನಯೋ ಸಮಾನೋ ಇ ಪ್ರತೀಯತೆ. ಯಥಾ ಚೋಕ್ತಂ ಶಾರದಾತನಯನ ಭವಪ್ರಕಾಶನೆ ಸ್ವಭಾವ ಖೇದ ಸೌಹಿತ್ಯ ವ್ಯಾಧಿ ಗರ್ಭಾದಿಭಿರ ಭವೇತ್. ಆಲಸ್ಯಂ ತತ್ಸಿರಃ ಶೂಲ ಜೃಂಭಣಾಕ್ಷಿ ವಿಮರ್ದನೈಃ ಸ್ತಂಭೇನ ಗಾತ್ರ ಮನಸೋ ಸ್ತ್ರೀ ನೀಚಾದೀಷು ವರ್ಣತೆ ಸರ್ವತ್ರ ಕಾರ್ಯ ಪ್ರದ್ವೇಷಾನ್ ನಿದ್ರಾ ತಂದ್ರೀ ನಿಷೇವನಾತ್ ಶಯನಾಸನ ರಾಗೇಣ ವರ್ಣ್ಯೋ ವಶಾವಿತರೇಷು ತು. ರಸಾಭಿವ್ಯಕ್ತೋ ಭಾವೋಯಂ ಮಹತ್ಪೂರ್ಣೋ ವರ್ತತೆ. ಯತಃ ವಿಭಾವಾನುಭವ ವಿಚಾರಿ ಸಂಯೋಗಾದರ್ಶ ನಿಷ್ಪತ್ತಿ ಇತ್ಯತ್ರ ವಿಚಾರಿ ಭಾವಃ ಅಪಿ ಮಹತ್ವಪೂರ್ಣಂ ದಾಯಿತ್ವಂ ನಿರ್ವಹಂತಿ. ಇದಾನೀಂ ದೈನ್ಯಂ ನಾಟ್ಯಶಾಸ್ತ್ರಸ್ಯ ಸಪ್ತಮೇ ಅಧ್ಯಾಯೇ ಭರತಮುನಿಃ ಆಲಸ್ಯ ವ್ಯಭಿಚಾರಿ ಭಾವ ನಿರೂಪಣಾನಂತರಂ ಅಷ್ಟಮಂ ವ್ಯಭಿಚಾರಿ ಭಾವಂ ದೈನ್ಯಂ ಇತ್ಥಂ ನಿರೂಪಯತಿ. ದೈನ್ಯಂ ನಾಮಕೋ ವ್ಯಭಿಚಾರಿ ಭಾವಃ ದುರ್ಗತಿ ಮನಸ್ತಾಪಾದಿಭಿರ್ವಿಭಾವೈಃ ಸಮುತ್ಪದ್ಯತೆ. ಅಯಂ ಧೃತಿ ಶಿರೋರೋಗ ಗಾತ್ರ ಗೌರವಾನ್ಯ ಮನಸ್ಕರ್ತ ಶುದ್ಧತಾ ತ್ಯಾಗಾದಿಭಿರ್ ಅನುಭಾವೈರ್ ಅಭಿನೇಯೋ ಭವತಿ. ಯಥಾ ಚಾಯಂ ಶ್ಲೋಕಃ ಚಿಂತೋತ ಸುಖ್ಯ ಸಮುತ್ಥ ದುಃಖಾದ್ಯಾಹವತಿ ದೀನತಾ ಪುಂಸಾಂ ಸರ್ವಮೃಜಾ ಪರಿಹಾರೈರ್ ವಿವಿಧೋ ಅಭಿನಯೋ ಭವೇತ್ತಸ್ಯ. ವಸ್ತುತಃ ದೈನ್ಯಂ ನಾಮ ಅನೌಜಸ್ಯಂ
दशरूपकारः नन्यमित्थं निरूपयति। दौरमत्यादयर अनुजस्यं नन्यं कार्ष्णां ऋजादिमत् बुद्धिहीनताधिकारणैः कान्त्योजसो क्षीणत्वं दैन्यं कथ्यते। दारिद्र्य न्यक्कारादि विभावैर अनुजस्कता चितसः दैन्यं, तत्र च कृष्णता मलिन वसन दंशनादयो अनुभावाः भवन्ति। उदाहरणं यथा वृद्धो अंधः पतिदेशमञ्चगतः स्थूणावशेषं गृहं कालो अभ्यर्णजलागमः कुशलिनी वत्सस्य वार्तापि नो यतनात संचित तैलबिन्दुघटिका भग्नेति पर्याकुला दृष्ट्वा गर्भभरालसां सुतवधूं श्वश्रूचिरं रोदिति। अत्र कस्याश्चित् वृद्धायाः दारिद्र्यं तज्जनितं दैन्यं च वर्णितं वर्तते। भवप्रकाशनकारस्तु दैन्यं औत्सुक्य दौर्गत्य चिन्ताहृत्तापसंभवम् अनुभावः शिरः शूल शिरो व्यावृत्तिधूननेः देहोपस्करणत्यागात् गात्रगौरवतो भवेत् इति। वस्तुतः एते भावाः रसोत्कर्षे तत्रोपयोगिनः भवन्ति। उद्दीपिता विभावैः स्वैरनुभावैश्च पोषिताः सात्विकभावैः संसर्गयोग्याः व्यभिचारी भावैः चित्रिताः स्थायी भावाः रसोपादान भूमयो भवन्ति। यदा येषां स्थायी भावानाम् आस्वाद्यमानरूपं प्रेक्षकानां मनोभिः प्रकटते तदा ते रसात्मरूपं धारयन्ति। यतः मनसः हलादजननं स्वादो रसः इति कथ्यते। इदानीं चिन्ता, दैन्यव्यभिचारी भावस्य स्वरूपनिरूपणानन्तरं नवमं चिन्ताम् इत्थं निरूपयति भरताचार्यः। अर्थात् चिन्ता नवमः व्यभिचारी भावः। चिन्ता नामक व्यभिचारी भावः दारिद्र्यैश्वर्यनाशश्च द्रव्यापहरणादिभिर्विभावैरुत्पद्यते। अस्याभिनयो निःश्वासेन उच्छ्वासेन संतापेन ध्यानेन अधोमुखचिन्तनेन क्षीणगात्रेनादिभिरनुभावैः प्रयुक्तव्यः। सन्दर्भेऽस्मिन् श्लोको प्राप्येते। ऐश्वर्यभ्रंशश्च द्रव्यक्षयजा बहुप्रकारातु हृदयवितर्कोपगता नृणां चिन्ता समुद्भवति। स्वच्छ्वासैर्निःश्वसितैः संतापैश्चैव हृदयशून्यतया अभिनेतव्या चिन्ता मृजाभिहीनैर्धृत्या च। अर्थात् ऐश्वर्यस्य विनाशेन इष्टद्रव्यस्यापहरणेन दारिद्र्येण प्रियवस्तुनः विनाशेन च अन्यैः कारणैः संशयस्वरूपा वितर्कात्मा चिन्ता उत्पद्यते। अस्य चिन्ताव्यभिचारी भावस्याभिनयो विविधैरनुभावैः करणीयः सम्पादनीयः वा। पण्डितराजस्तु चिन्तामित्थं निरूपयति। इष्ट अप्राप्ति अनिष्ट प्राप्त्यादिजनितो ध्यानापरपर्यायो वैवर्ण्य भूलेखनाधो मुखत्वादिहेतुः चित्तवृत्तिविशेषः चिन्ता। अर्थात् इष्टस्य अप्राप्तिर अनिष्टस्य प्राप्तिः चिन्तायाः कारणं भवति। ध्यानम् अपरपर्यायो यस्य सः भूलेखनम् अधोमुखत्वं च चिन्तायाः कार्यम्। उदाहरणं यथा अधरज्योतिरस्तपल्लवा मुखशोभा शशिकान्तिलङ्घिनी अकृतप्रतिमा तनुः कृता विधिना कस्य कृते मृगीदृशः। अत्र तस्याः पूर्ववर्णित नायिकायाः अप्राप्तिश्चिन्तायाः कारणतया विभावः अनुताप सस्वत उच्छ्वासोच्छ्वास प्रभृतयश्च शब्दानुक्तत्वेऽपि कार्यतया गम्यमानाः अनुभावाः विद्यन्ते। चिन्ताव्यभिचारी भावः काव्येषु नाट्येषु च बहुधा प्रयुज्यते। नैकेषु स्थायीभावेषु चिन्ताभावस्य चित्रणं जायते। यतः काव्येषु नाट्येषु च प्रायशः लोके जनानां या चिन्ता दृश्यते तस्याः चित्रणं काव्येषु नाट्येषु प्राप्यते, वर्णनं च क्रियते कविभिः। इदानीं मोहः, चिन्तायाः निरूपणानन्तरं दशमं व्यभिचारी भावं मोहं निरूपयति भरतमुनिः नाट्यशास्त्रस्य सप्तमे अध्याये। यथा मोहो नाम दैवोपघात व्यसनाभिघात व्याधिभयावेग पूर्ववैरानुस्मरणादिभिर्विभावैः समुत्पद्यते। तस्याः निश्चैतन्य भ्रमण पतन आघूर्णन दर्शनादिभिरनुभावैरभिनयः प्रयोक्तव्यः। अर्थात् मोहो नामको व्यभिचारी भावः दैवोपघातेन अकस्माताभिघातेन विपत्तया रोगेण भयेन आवेगेन पूर्ववैरस्य स्मरणेन तथा अन्यैः विभावैः समुत्पद्यते। अस्याभिनयो निश्चितनत्वेन भ्रमणेन
ಪತ್ತನೇನ ಆಘೂರ್ಣನೇನ ಅದರ್ಶನೇನ ಚಾನುಭಾವೈಃ ಕರಣೀಯಃ. ವಸ್ತುತಃ ಚಿತ್ತಸ್ಯ ಶೂನ್ಯತ್ವಂ ಮೋಹಃ ಯೇನ ಮನೋ ಮುಹ್ಯತಿ ಸಂದರ್ಭೇಯಸ್ಮಿನ್ ಶ್ಲೋಕೋ ಪ್ರಾಪ್ಯತೆ ನಾಟ್ಯಶಾಸ್ತ್ರೇ ಯಥಾ ಅಸ್ಥಾನೇ ತಸ್ಕರಾಣ ದೃಷ್ಟ್ವಾ ತ್ರಾಶನೈರ್ ವಿವಿಧೈರಪಿ ತತ್ ಪ್ರತಿಕಾರ ಶೂನ್ಯಸ್ಯಃ ಮೋಹ ಸಮುಪಜಾಯತೆ ವ್ಯಸನಾಭಿಘಾತ ಭಯಪೂರ್ವ ವೈರ ಸಂಸ್ಮರಣ ರೋಗಜೋ ಮೋಹ ಸರ್ವೇಂದ್ರಿಯ ಸಂಮೋಹಾತ್ ತಸ್ಯಾಭಿನಯ ಪ್ರಯೋಕ್ತವ್ಯಃ ಮತ್ಸರಾತ್ ಪ್ರಹರಾಚ್ಚಾಪಿ ಮೋಹ ಜಾಯತೆ ಮೋಹೇ ಚೇತನಾ ನಿಶ್ಚೇಷ್ಟಾ ಸಂಜಾಯತ್. ಉದಾಹರಣಂ ಯಥಾ ಉತ್ತರ ರಾಮಚರಿತ ನಾಟಕೆ ವಿನಿಶ್ಚೇತುಂ ಶಕ್ಯೋ ನ ಸುಖಮಿತಿ ವಾ ದುಃಖಮಿತಿ ವಾ ಪ್ರಮೋಹೋ ನಿದ್ರಾ ವಾ ಕಿಮು ವಿಷ ವಿಸರ್ಪಃ ಕಿಮು ಮದಃ ತವ ಸ್ಪರ್ಶೇ ಸ್ಪರ್ಶೇ ಮಮ ಹಿ ಪರಿಮೂಢೇಂದ್ರಿಯ ಗಣೋ ವಿಕಾರಃ ಕೋಪ್ಯಂತರ ಜಡಯತಿ ಚ ತಾಪಂ ಕುರುತೆ. ಪದ್ಯೇಸ್ಮಿನ್ ರಾಮಃ ಸೀತಾಂ ಪ್ರತಿ ಕಥಯತಿ. ಅತ್ರ ಮೋಹ ವ್ಯಭಿಚಾರಿ ಭಾವಸ್ಯ ವಿಭಾವಾನುಭಾವಃ ವರ್ತಂತೆ. ಪಂಡಿತರಾಜ ಜಗನ್ನಾಥಸ್ತು ಮೋಹಂ ಇತ್ಥಂ ನಿರೂಪಯತಿ. ಭಯ ವಿಯೋಗಾದಿ ಪ್ರಯೋಜ್ಯ ವಸ್ತು ತತ್ವಾನವಧಾರಣಿ ಚಿತ್ತವೃತ್ತಿರ ಮೋಹ. ಅರ್ಥಾತ್ ಭಯ ವಿಯೋಗ ಪ್ರವೃತ್ತಿಭಿರ ವ್ಯಾಕುಲತ್ವಂ ತೇನ ಚ ಮೋಹಃ ಜನ್ಯತೆ ಇತಿ. ಮೋಹೇ ಸತಿ ಚ ಕಸ್ಯಾಪಿ ವಸ್ತುನಃ ತತ್ವಾವಧಾರಣಂ ನ ಭವತಿ ಇತಿ ತದಾಖ್ಯಾನಂ. ಅತಃ ಭಯಾದಿಜನ್ಯ ವ್ಯಾಕುಲತ್ವಜನ್ಯಃ ವಸ್ತು ತತ್ವಾನವಧಾರಣ ಜನಕಃ ಚಿತ್ತವೃತ್ತಿವಿಶೇಷಃ ಮೋಹಃ ಇತ್ಯರ್ಥಃ. ವಸ್ತುತಃ ಕರ್ತವ್ಯತಾಯಾಂ ಅಂತಃಕರಣ ಶೂನ್ಯತ್ವಂ ಮೋಹಃ ಕಥ್ಯತೆ. ಮೋಹೇ ಸತಿ ಯಥಾರ್ಥತಾಯಾಃ ಜ್ಞಾನಂ ವಿನಶ್ಯತೆ ಇತಿ. ಇದಾನೀಂ ಸ್ಮೃತಿಃ ಮೋಹ ವ್ಯಭಿಚಾರಿ ಭಾವಸ್ಯ ಸ್ವರೂಪ ನಿರೂಪಣಾನಂತರಂ ಏಕಾದಶಂ ವ್ಯಭಿಚಾರಿ ಭಾವಂ ಸ್ಮೃತಿಂ ನಿರೂಪಯತಿ ಭರತಮುನಿಃ. ನಾಟ್ಯಶಾಸ್ತ್ರಸ್ಯ ಸಪ್ತಮೇ ಅಧ್ಯಾಯ. ಯಥಾ ಚ ಸ್ಮೃತಿರ ನಾಮ ಸುಖ ದುಃಖ ಕೃತಾನಾಂ ಭಾವಾನಾಂ ಅನುಸ್ಮರಣಂ ಸಾ ಚ ಸ್ವಾಸ್ಥ್ಯ ಜಘನ್ಯ ರಾತ್ರಿ ನಿದ್ರಾಚ್ಛೇದ ಸಮಾನ ದರ್ಶನೋದಾಹರಣ ಚಿಂತಾಭ್ಯಾಸಾದಿಭಿರ ವಿಭಾವೈಃ ಸಮುತ್ಪದ್ಯತೆ. ತಾಮಭಿನಯೇತ್ ಶಿರಃ ಕಂಪನಾವಲೋಕನ ಭ್ರೂ ಸಮುನ್ನಮನಾದಿಭಿರನುಭಾವೈಃ. ಅರ್ಥಾತ್ ಸ್ಮೃತಿರ ನಾಮಕ ವ್ಯಭಿಚಾರಿ ಭಾವಃ ಸುಖ ದುಃಖ ಪ್ರದಾತ್ರೀಣಾಂ ಭಾವಾನಾಂ ಅನುಸ್ಮರಣಂ ಕಥ್ಯತೆ. ಸಾ ಸ್ವಾಸ್ಥ್ಯೇನ ರಾತ್ರೌ ನಿದ್ರಾಭಂಗೇನ ಸಮಾನ ದರ್ಶನೇನೋದಾಹರಣೇನ ಚಿಂತೆಯ ಅಭ್ಯಾಸೇನ ಅನ್ಯೈಶ್ಚ ವಿಭಾವೈಃ ಉತ್ಪದ್ಯತೆ. ಅಸ್ಯಾಭಿನಯಃ ಶಿರಃ ಕಂಪನೇನ ಅವಲೋಕನೇನ ಭ್ರೂ ವಿಕ್ಷೇಪೇನಾದಿಭಿರನುಭಾವೈಃ ಕರಣೀಯಃ. ಸಂದರ್ಭೇಯಸ್ಮಿನ್ ನಾಟ್ಯಶಾಸ್ತ್ರೇ ಶ್ಲೋಕೋ ಪ್ರಾಪ್ಯೇತೆ. ಯಥಾ ಸುಖ ದುಃಖ ಮತಿಕ್ರಾಂತಂ ತಥಾ ಮತಿ ವಿಭಾವಿತಂ ಯಥಾ ವೃತ್ತಂ ಚಿರ ವಿಸ್ಮೃತಂ ಸ್ಮರತಿ ಯಃ ಸ್ಮೃತಿಮಾನತಿ ವೇದಿತವ್ಯೋಸೌ. ಸ್ವಾಸ್ಥ್ಯಾಭ್ಯಾಸ ಸಮುತ್ಥಾ ಶ್ರುತಿದರ್ಶನ ಸಂಭವ ಸ್ಮೃತಿರ ನಿಪುನೈಃ ಶಿರೆ ಉದವಾಹನ ಕಂಪೈರ್ ಭ್ರೂಕ್ಷೇಪೈಶ್ಚಾಭಿನೇತವ್ಯ. ಭರತ ಪರವರ್ತಿಭಿರಾಚಾರ್ಯೈಃ ಸ್ಮೃತಿ ವ್ಯಭಿಚಾರಿ ಭಾವಃ ಭಿನ್ನರೀತ್ಯ ನಿರೂಪ್ಯತೆ. ಯಥಾ ಚೋಕ್ತಂ ದಶರೂಪ ಕಾರಣ ಸದೃಶ ಜ್ಞಾನ ಚಿಂತಾದ್ಯೈಃ ಸಂಸ್ಕಾರಾತ್ ಸ್ಮೃತಿರತ್ರ ಚ ಜ್ಞಾತತ್ವೇನಾರ್ಥ ಭಾಸಿನ್ಯಾಂ ಭ್ರೂ ಸಮುನ್ನಯನಾದಯಃ. ಸ್ಮೃತಾಭಸ್ಮಾಭಿಃ ಪೂರ್ವ ಜ್ಞಾತಸ್ಯ ವಸ್ತುನಃ ಪುನಃ ಜ್ಞಾನ ಪ್ರಾಪ್ತಿಃ ಸ್ಮೃತಿರಿತಿ. ಶಾರದಾತನಯೇನ ತು ದೇಶಕಾಲೋಪಯುಕ್ತಾನಾಂ ಸುಖ ದುಃಖಾನುಷಂಗಿನಾಂ ಚಿರ ವಿಸ್ಮೃತ ವಸ್ತುನಾಂ ಸ್ಮರಣಂ ಸ್ಮೃತಿರುಚ್ಯತೆ. ಅಸ್ಯಾ ವಿಭಾವಾನುಭಾವಾಸ್ತು ಪೂರ್ವಮೇವ ನಿರೂಪಿತಾಃ. ವಸ್ತುತಃ ದೇಶಾಂತರೆ ಅನುಭೂತಸ್ಯ ತಥಾ ಕಾಲಾಂತರೆ ಅಪಿ ಚ ತದ್ದೇಶಾದ್ ವಿಶಿಷ್ಟಸ್ಯ ಪುನರಾಲೋಚನಂ ಸ್ಮೃತಿಃ ಕಥ್ಯತೆ. ಸ್ಮೃತಿ ಶಬ್ದಃ ಸ್ಮೃತಿ ಧಾತುರ್ ನಿಷ್ಪದ್ಯತೆ. ಸ್ಮರತಿ ಸ್ಮರ್ಯತೆ ಸ್ಮಾರಯತಿ ಇತಿವ ಸ್ಮೃತಿಃ. ಅರ್ಥಾತ್ ಯಾ ಸ್ಮರತಿ ಯಯಾ ಸ್ಮರ್ಯತೆ ಯಾ ಚ ಸ್ಮಾರಯತಿ ಇತಿ ಸಾ ಸ್ಮೃತಿಃ. ಅನುಭೂತೆ ಅರ್ಥೆ ತರ್ಕಪೂರ್ಣ ಬುದ್ಧಿವಿಶೇಷ ಸ್ಮೃತಿ ಕಥ್ಯತೆ. ಸ್ಮೃತಿರ ಅನುಸ್ಮರಣಮೇವ. ಪಂಡಿತರಾಜಸ್ತು ಸಂಸ್ಕಾರಜನ್ಯಂ ಜ್ಞಾನಂ ಸ್ಮೃತಿ ಇತಿ ಪ್ರತಿಪಾದಿತವಾನ್. ಸ್ಮೃತಿ ವ್ಯಭಿಚಾರಿ ಭಾವಸ್ಯ ಕಾವ್ಯೇಷು ನಾಟ್ಯೇಷು ಚ ವಿಶಿಷ್ಟಂ ಚಿತ್ರಣಂ ವರ್ಣನಂ ಚ ಪ್ರಾಪ್ಯತೆ. ಅಭಿಜ್ಞಾನ ಶಾಕುಂತಲೆ ಸ್ಮೃತ್ಯಾಃ ವೈಶಿಷ್ಟ್ಯಂ ಅಸ್ಮಾಭಿಃ ಜ್ಞಾಯತೆ ಏವ. ಉದಾಹರಣಂ ಯಥಾ ಮಾಲತಿ ಮಾಧವೇ ಲೀನೈವ ಪ್ರತಿಬಿಂಬಿತೈವ ಲಿಖಿತೈವೋತ ಕಿರಣ ರೂಪೇವ ಚ ಪ್ರತ್ಯುಕ್ತೈವ ಚ ವಜ್ರಸಾರ ಘಟಿತೈವಾಂತ ನಿಖಾತೈವ ಚ ಸಾನಶ್ಚಿತಸೀ ಕೀಲಿತೈವ ವಿಶಿಖೈ ಸಚೇತೋ ಭುವಃ ಪಂಚಭಿರ್
चिंता संतति तंतुजालन्विडस्युतैव लग्ना प्रिया। अत्र मालत्याः स्मृतौ माधवस्य कथनं वर्तते, अतो अत्र स्मृति व्यभिचारी भावः वर्तते। इदानीं धृतिः धृतिर्नामकं द्वादशं व्यभिचारी भावम् इत्थं निरूपयति भरतमुनिः। शौर्य विज्ञान श्रुति विभव शौचाचार गुरु भक्त्यधिक मनोरथार्थ लाभ क्रीडादिभिर्विभावैः समुत्पद्यते। ताम् अभिनयेत् प्राप्तानां विषयानाम् उपभोगाद् अप्राप्तातीतोपहत विनष्टानाम् अनुशोचनादिभिरनुभावैः। अर्थात् धृतिनामको व्यभिचारी भावः शौर्येण विज्ञानेन श्रुत्या ऐश्वर्येण पवित्रतया आचारेण गुरुभक्तया मनोरथेन अर्थलाभेन क्रीडादिभिर्विभावैः समुत्पद्यते। अस्याभिनयः प्राप्तविषयानाम् उपभोगेन अप्राप्तेन अतीतेनोपहृतेन विनष्ट विषयानाम् अनुशोचनेन अन्यैश्चानुभावैः करणीयः। सन्दर्भेऽस्मिन् नाट्यशास्त्रे श्लोकद्वयं प्राप्यते, यथा विज्ञान शौच विभव श्रुति शक्ति समुद्भवा धृतिः सद्भिः भय शोक विषादाद्यै रहिता तु सदा प्रयोक्तव्या। प्राप्तानाम् उपभोगः शब्दरस स्पर्श रूप गन्धानाम् अप्राप्तैश्च न शोको यस्याम् हि भवेद् धृतिः सा तु। धर्तानुसारं यानि वस्तूनि प्राप्तानि सन्ति तेषाम् उपभोगः, यानि च अप्राप्तानि अतीतानि विनष्टानि च सन्ति तेषु अननुशोचनं धृतिरस्ति। वस्तुतः धृतिर्नाम संतोषः, यथा चोक्तं दशरूपकारण संतोषः ज्ञानशक्त्यादेर धृतिर अभ्यग्रभोगकृत। अर्थात ज्ञानेन शक्त्यादिकारणैर उत्पन्नः तथा भूतः संतोषः येन अभ्यग्ररूपेण कर्मफलम् भुञ्जीत स संतोषभावः एव धृतिः कथ्यते। तत्र ज्ञानाद् उत्पन्ना धृतिर्यथा वयम् इह परितुष्टा बलकलेः त्वं च लक्षम्या समयः परितोषो निर्विशेषो विशेषः। स तु भवतु दरिद्रो यस्य तृष्णा विशाला मनसि च परितुष्टेको अर्थवान् को दरिद्रः। अत्र ज्ञानविभावेन धृतिर्व्यभिचारी भावः समुत्पद्यते, शक्तितो अपि धृतिरुत्पद्यते। यथा राज्यं निर्जितशत्रु युग्सचिवे न्यस्तः समस्तो भरः सम्यक् पालन पालिताः प्रशमिता शेषोपसर्गाः प्रजाः। द्योतस्य सुता वसन्त समयस्त्वं सेति नाम्ना धृतिं कामः कामोपेत्वयं मम पुनरमन्ये महानुत्सवः। अत्रापि धृतिर्भावः ध्वन्यते, वस्तुतः या शोकहर्षयोरेकरूपा सेवचित्तवृत्तिर्धृतिः कथ्यते। पण्डितराजस्तु धृतिव्यभिचारी भावमित्थं निरूपयति, लोभशोकभयादिजनितोप्लव निवारणकारणीभूतः चित्तवृत्तिविशेषो धृतिः। अर्थात् लोभशोकभयादिभिर्जनितस्य उपलवस्य चित्तक्षोभ रूपोपद्रवस्य निवारणे कारणीभूतः चित्तवृत्ति विशेषः धृतिर इत्यर्थः। वस्तुतः शास्त्रज्ञान संपत्त्या विवेकाद्भुतं धैर्यं चापलं उपशमयति धृतिः। मानवेषु शौर्यात् विज्ञानात् पवित्राचारात् गुरुभक्तितः शास्त्रज्ञान प्रभावात् नानार्थ प्राप्तितश्चापि समुत्पद्यते। अस्याः धृतिरभिनयो वर्णनं च काव्येषु नाट्येषु वा प्रभूत रूपेण प्राप्यते, क्रियते च महाकविः इति। इत्थं पाठेऽस्मिन् नाट्यशास्त्रस्य सप्तमाध्यायम् अधिकृत्य विशेषरूपेण व्यभिचारिभावस्य स्वरूपनिरूपणम् अथ च श्रमाद आरभ्य धृतिपर्यन्तं सप्त व्यभिचारिभावाः मया अत्र निरूपिताः। तेनैव साकं भावस्वरूपं रसभावयोः सम्बन्धः अपि अत्र निरूपितः। अथ च श्रमाद आरभ्य धृतिपर्यन्तं ये सप्त व्यभिचारी भावाः अत्र सलक्षणं सदाहरणं च मया निरूपिताः, तेषां व्यभिचारी भावानां विभावानुभावादयो अपि अत्र निरूपिताः। यद्यपि अत्र व्यभिचारी भावस्य निरूपणं नाट्यशास्त्रग्रन्थम् आश्रित्येव प्रधानरूपेण कृतं, तथापि मध्ये मध्ये अन्ये ये नाट्यशास्त्रीयाः ग्रन्थाः सन्ति यथा दशरूपकं, साहित्यदर्पणः, भावप्रकाशनं, रसगङ्गाधरः, एते ग्रन्थाः अपि अत्र मध्ये मध्ये उद्धृताः सन्ति। अर्थात्
ये व्यभिचारी भावाः अत्र निरूपिताः तेषां व्यभिचारी भावानां तेषु तेषु ग्रन्थेषु किं किं लक्षणं किं किं च उदाहरणं शास्त्रकारैः प्रतिपादितमस्ति तदपि अत्र मया निरूपितम्। आशासे अनेन निरूपणेन व्यभिचारी भावानां निरूपणं समीचीनतया भविष्यति इति। धन्यवादः, नमस्कारः।